श्रीसूर्याष्टकम् यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्याशुरथाङ्गवर्गः गावो मृगाः समुदिताश्चरन्ति मार्तण्डमाकाशमणिं तमीडे आशाः समस्ता मुदिता भवन्ति गाढं तमोद्योर्विजहाति विश्वक ग्राम्या जनः कर्मणि सम्प्रवृत्तः मार्तण्डमाकाशमणिं तमीडे स्वाहा स्वधाकाररवं द्विजेन्द्रः कुर्वन्ति कुत्रापि च वेदपाठं पान्था मुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति गायन्ति नृत्यन्ति नमन्ति भक्त्या मार्तण्डमाकाशमणिं तमीडे छात्रः सतीर्थे रथवा वयस्य सार्धं हसन्तो निकटं गुरूणां गच्छन्ति विद्या ध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे शीतार्तदेहा मनुजः प्रसन्नः कुर्वन्ति कार्याणि समीहितानि विद्यां यथा प्राप्य विदः प्रभग्ना मार्ताण्डमाकाशमणिं तमीडे येन हि कामुस्मिककार्यजातं देवादिसन्तोषकरं विभाति योऽसौ विवस्वान् सकलार्थदातां मार्ताण्डमाकाशमणिं तमीडे ब्रह्मेश हरियादिसमस्तदावाः श्रुता हि नो चाक्षुषगोचरास्ते साक्षादसौ दृष्टिपुरागतो यो मार्ताण्डमाकाशमणिं तमीडे सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्याशुरथाङ्गवर्गः गावो मृगाः समुदिताश्चरन्ति मार्तण्डमाकाशमणिं तमीडे आशाः समस्ता मुदिता भवन्ति गाढं तमोद्योर्विजहाति विश्वक ग्राम्या जनः कर्मणि सम्प्रवृत्तः मार्तण्डमाकाशमणिं तमीडे स्वाहा स्वधाकाररवं द्विजेन्द्रः कुर्वन्ति कुत्रापि च वेदपाठं पान्था मुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति गायन्ति नृत्यन्ति नमन्ति भक्त्या मार्तण्डमाकाशमणिं तमीडे छात्रः सतीर्थे रथवा वयस्य सार्धं हसन्तो निकटं गुरूणां गच्छन्ति विद्या ध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे शीतार्तदेहा मनुजः प्रसन्नः
कुर्वन्ति कार्याणि समीहितानि विद्यां यथा प्राप्य विदः प्रभग्ना मार्ताण्डमाकाशमणिं तमीडे येन हि कामुस्मिककार्यजातं देवादिसन्तोषकरं विभाति योऽसौ विवस्वान् सकलार्थदाता मार्ताण्डमाकाशमणिं तमीडे ब्रह्मेश हरियादिसमस्तदावाः श्रुता हि नो चाक्षुषगोचरास्ते साक्षादसौ दृष्टिपुरागतो यो मार्ताण्डमाकाशमणिं तमीडे सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्याशुरथाङ्गवर्गः गावो मृगाः समुदिताश्चरन्ति मार्तण्डमाकाशमणिं तमीडे आशाः समस्ता मुदिता भवन्ति गाढं तमोद्योर्विजहाति विश्वक ग्राम्या जनाः कर्मणि सम्प्रवृत्तः मार्तण्डमाकाशमणिं तमीडे स्वाहा स्वधाकाररवं द्विजेन्द्रः कुर्वन्ति कुत्रापि च वेदपाठं पान्था मुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति गायन्ति नृत्यन्ति नमन्ति भक्त्या मार्तण्डमाकाशमणिं तमीडे छात्रः सतीर्थे रथवा वयस्य सार्धं हसन्तो निकटं गुरूणां गच्छन्ति विद्या ध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे शीतार्तदेहा मनुजः प्रसन्नः कुर्वन्ति कार्याणि समीहितानि विद्यां यथा प्राप्य विदः प्रभग्ना मार्ताण्डमाकाशमणिं तमीडे येन हि कामुस्मिककार्यजातं देवादिसन्तोषकरं विभाति योऽसौ विवस्वान् सकलार्थदाता मार्ताण्डमाकाशमणिं तमीडे ब्रह्मेश हरियादिसमस्तदावाः श्रुता हि नो चाक्षुषगोचरास्ते साक्षादसौ दृष्टिपुरागतो यो मार्ताण्डमाकाशमणिं तमीडे सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्याशुरथाङ्गवर्गः गावो मृगाः समुदिताश्चरन्ति मार्तण्डमाकाशमणिं तमीडे आशाः समस्ता मुदिता भवन्ति गाढं तमोद्योर्विजहाति विश्वक ग्राम्या जनाः कर्मणि सम्प्रवृत्तः मार्तण्डमाकाशमणिं तमीडे
स्वाहा स्वधा काररवं द्विजेन्द्रः कुर्वन्ति कुत्रापि च वेदपाठं पान्था मुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति गायन्ति नृत्यन्ति नमन्ति भक्त्या मार्तण्डमाकाशमणिं तमीडे छात्रः सतीर्थे रथवा वयस्य सार्धं हसन्तो निकटं गुरूणां गच्छन्ति विद्या ध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे शीतार्तदेहा मनुजः प्रसन्नः कुर्वन्ति कार्याणि समीहितानि विद्यां यथा प्राप्य विदः प्रभग्ना मार्ताण्डमाकाशमणिं तमीडे येन हि कामुस्मिककार्यजातं देवादिसन्तोषकरं विभाति योऽसौ विवस्वान् सकलार्थदाता मार्ताण्डमाकाशमणिं तमीडे ब्रह्मेश हरियादिसमस्तदावाः श्रुता हि नो चाक्षुषगोचरास्ते साक्षादसौ दृष्टिपुरागतो यो मार्ताण्डमाकाशमणिं तमीडे सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्याशुरथाङ्गवर्गः गावो मृगाः समुदिताश्चरन्ति मार्तण्डमाकाशमणिं तमीडे आशाः समस्ता मुदिता भवन्ति गाढं तमोद्योर्विजहाति विश्वक् ग्राम्या जनाः कर्मणि सम्प्रवृत्ताः मार्तण्डमाकाशमणिं तमीडे स्वाहा स्वधा काररवं द्विजेन्द्रः कुर्वन्ति कुत्रापि च वेदपाठं पान्था मुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति गायन्ति नृत्यन्ति नमन्ति भक्त्या मार्तण्डमाकाशमणिं तमीडे छात्रः सतीर्थे रथवा वयस्य सार्धं हसन्तो निकटं गुरूणां गच्छन्ति विद्या ध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे शीतार्तदेहा मनुजः प्रसन्नः कुर्वन्ति कार्याणि समीहितानि विद्यां यथा प्राप्य विदः प्रभग्ना मार्ताण्डमाकाशमणिं तमीडे येन हि कामुस्मिककार्यजातं देवादिसन्तोषकरं विभाति योऽसौ विवस्वान् सकलार्थदाता मार्ताण्डमाकाशमणिं तमीडे ब्रह्मेश हरियादिसमस्तदावाः श्रुता हि नो चाक्षुषगोचरास्ते
साक्षादसौ दृष्टिपुरागतो यो मार्ताण्डमाकाशमणिं तमीडे सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्याशुरथाङ्गवर्गः गावो मृगाः समुदिताश्चरन्ति मार्तण्डमाकाशमणिं तमीडे आशाः समस्ता मुदिता भवन्ति गाढं तमोद्योर्विजहाति विश्वक ग्राम्या जनाः कर्मणि सम्प्रवृत्तः मार्तण्डमाकाशमणिं तमीडे स्वाहा स्वधाकाररवं द्विजेन्द्रः कुर्वन्ति कुत्रापि च वेदपाठं पान्था मुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति गायन्ति नृत्यन्ति नमन्ति भक्त्या मार्तण्डमाकाशमणिं तमीडे छात्रः सतीर्थे रथवा वयस्यः सार्धं हसन्तो निकटं गुरूणां गच्छन्ति विद्या ध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे शीतार्तदेहा मनुजः प्रसन्नः कुर्वन्ति कार्याणि समीहितानि विद्यां यथा प्राप्य विदः प्रभग्ना मार्ताण्डमाकाशमणिं तमीडे येन हि कामुस्मिककार्यजातं देवादिसन्तोषकरं विभाति योऽसौ विवस्वान् सकलार्थदाता मार्ताण्डमाकाशमणिं तमीडे ब्रह्मेश हरियादिसमस्तदावाः श्रुता हि नो चाक्षुषगोचरास्ते साक्षादसौ दृष्टिपुरागतो यो मार्ताण्डमाकाशमणिं तमीडे सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्याशुरथाङ्गवर्गः गावो मृगाः समुदिताश्चरन्ति मार्तण्डमाकाशमणिं तमीडे आशाः समस्ता मुदिता भवन्ति गाढं तमोद्योर्विजहाति विश्वक ग्राम्या जनाः कर्मणि सम्प्रवृत्तः मार्तण्डमाकाशमणिं तमीडे स्वाहा स्वधाकाररवं द्विजेन्द्रः कुर्वन्ति कुत्रापि च वेदपाठं पान्था मुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति गायन्ति नृत्यन्ति नमन्ति भक्त्या मार्तण्डमाकाशमणिं तमीडे
छात्रः सतीर्थे रथवा वयस्य सार्धं हसन्तो निकटं गुरूणां गच्छन्ति विद्याध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे शीतार्तदेहा मनुजः प्रसन्नः कुर्वन्ति कार्याणि समीहितानि विद्यां यथा प्राप्य विदः प्रभग्ना मार्ताण्डमाकाशमणिं तमीडे येन हि कामुस्मिककार्यजातं देवादिसन्तोषकरं विभाति योऽसौ विवस्वान् सकलार्थदातां मार्ताण्डमाकाशमणिं तमीडे ब्रह्मेश हरियादिसमस्तदावाः श्रुता हि नो चाक्षुषगोचरास्ते साक्षादसौ दृष्टिपुरागतो यो मार्ताण्डमाकाशमणिं तमीडे सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्याशुरथाङ्गवर्गः गावो मृगाः समुदिताश्चरन्ति मार्तण्डमाकाशमणिं तमीडे आशाः समस्ता मुदिता भवन्ति गाढं तमोद्योर्विजहाति विश्वक् ग्राम्या जनाः कर्मणि सम्प्रवृत्तः मार्तण्डमाकाशमणिं तमीडे स्वाहा स्वधाकाररवं द्विजेन्द्रः कुर्वन्ति कुत्रापि च वेदपाठं पान्था मुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति गायन्ति नृत्यन्ति नमन्ति भक्त्या मार्तण्डमाकाशमणिं तमीडे छात्रः सतीर्थे रथवा वयस्य सार्धं हसन्तो निकटं गुरूणां गच्छन्ति विद्याध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे शीतार्तदेहा मनुजः प्रसन्नः कुर्वन्ति कार्याणि समीहितानि विद्यां यथा प्राप्य विदः प्रभग्ना मार्ताण्डमाकाशमणिं तमीडे येन हि कामुस्मिककार्यजातं देवादिसन्तोषकरं विभाति योऽसौ विवस्वान् सकलार्थदातां मार्ताण्डमाकाशमणिं तमीडे ब्रह्मेश हरियादिसमस्तदावाः श्रुता हि नो चाक्षुषगोचरास्ते साक्षादसौ दृष्टिपुरागतो यो मार्ताण्डमाकाशमणिं तमीडे सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्याशुरथाङ्गवर्गः गावो मृगाः समुदिताश्चरन्ति
मार्तण्डमाकाशमणिं तमीडे आशाः समस्ता मुदिता भवन्ति गाढं तमोद्योर्विजहाति विश्वक ग्राम्या जनः कर्मणि सम्प्रवृत्तः मार्तण्डमाकाशमणिं तमीडे स्वाहा स्वधाकाररवं द्विजेन्द्रः कुर्वन्ति कुत्रापि च वेदपाठं पान्थामुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति गायन्ति नृत्यन्ति नमन्ति भक्त्या मार्तण्डमाकाशमणिं तमीडे छात्रः सतीर्थे रथवा वयस्य सार्धं हसन्तो निकटं गुरूणां गच्छन्ति विद्या ध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे शीतार्तदेहा मनुजः प्रसन्नः कुर्वन्ति कार्याणि समीहितानि विद्यां यथा प्राप्य विदः प्रभग्ना मार्ताण्डमाकाशमणिं तमीडे येन हि कामुस्मिककार्यजातं देवादिसन्तोषकरं विभाति योऽसौ विवस्वान् सकलार्थदातां मार्ताण्डमाकाशमणिं तमीडे ब्रह्मेश हरियादिसमस्तदावाः श्रुता हि नो चाक्षुषगोचरास्ते साक्षादसौ दृष्टिपुरागतो यो मार्ताण्डमाकाशमणिं तमीडे सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्याशुरथाङ्गवर्गः गावो मृगाः समुदिताश्चरन्ति मार्तण्डमाकाशमणिं तमीडे आशाः समस्ता मुदिता भवन्ति गाढं तमोद्योर्विजहाति विश्वक ग्राम्या जनः कर्मणि सम्प्रवृत्तः मार्तण्डमाकाशमणिं तमीडे स्वाहा स्वधाकाररवं द्विजेन्द्रः कुर्वन्ति कुत्रापि च वेदपाठं पान्थामुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति गायन्ति नृत्यन्ति नमन्ति भक्त्या मार्तण्डमाकाशमणिं तमीडे छात्रः सतीर्थे रथवा वयस्य सार्धं हसन्तो निकटं गुरूणां गच्छन्ति विद्या ध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे शीतार्तदेहा मनुजः प्रसन्नः कुर्वन्ति कार्याणि समीहितानि विद्यां यथा प्राप्य विदः प्रभग्ना मार्ताण्डमाकाशमणिं तमीडे येन हि कामुस्मिककार्यजातं
देवादिसन्तोषकरं विभाति योऽसौ विवस्वान् सकलार्थदातां मार्ताण्डमाकाशमणिं तमीडे ब्रह्मेश हरियादिसमस्तदावाः श्रुता हि नो चाक्षुषगोचरास्ते साक्षादसौ दृष्टिपुरागतो यो मार्ताण्डमाकाशमणिं तमीडे सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्याशुरथाङ्गवर्गः गावो मृगाः समुदिताश्चरन्ति मार्तण्डमाकाशमणिं तमीडे आशाः समस्ता मुदिता भवन्ति गाढं तमोद्योर्विजहाति विश्वक ग्राम्या जनाः कर्मणि सम्प्रवृत्तः मार्तण्डमाकाशमणिं तमीडे स्वाहा स्वधाकाररवं द्विजेन्द्रः कुर्वन्ति कुत्रापि च वेदपाठं पान्था मुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति गायन्ति नृत्यन्ति नमन्ति भक्त्या मार्तण्डमाकाशमणिं तमीडे छात्रः सतीर्थे रथवा वयस्य सार्धं हसन्तो निकटं गुरूणां गच्छन्ति विद्याध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे शीतार्तदेहा मनुजः प्रसन्नः कुर्वन्ति कार्याणि समीहितानि विद्यां यथा प्राप्य विदः प्रभग्ना मार्ताण्डमाकाशमणिं तमीडे येन हि कामुस्मिककार्यजातं देवादिसन्तोषकरं विभाति योऽसौ विवस्वान् सकलार्थदातां मार्ताण्डमाकाशमणिं तमीडे ब्रह्मेश हरियादिसमस्तदावाः श्रुता हि नो चाक्षुषगोचरास्ते साक्षादसौ दृष्टिपुरागतो यो मार्ताण्डमाकाशमणिं तमीडे सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्याशुरथाङ्गवर्गः गावो मृगाः समुदिताश्चरन्ति मार्तण्डमाकाशमणिं तमीडे आशाः समस्ता मुदिता भवन्ति गाढं तमोद्योर्विजहाति विश्वक ग्राम्या जनाः कर्मणि सम्प्रवृत्तः मार्तण्डमाकाशमणिं तमीडे स्वाहा स्वधाकाररवं द्विजेन्द्रः कुर्वन्ति कुत्रापि च वेदपाठं पान्था मुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे
देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति गायन्ति नृत्यन्ति नमन्ति भक्त्या मार्तण्डमाकाशमणिं तमीडे छात्रः सतीर्थे रथवा वयस्य सार्धं हसन्तो निकटं गुरूणां गच्छन्ति विद्या ध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे शीतार्तदेहा मनुजः प्रसन्नः कुर्वन्ति कार्याणि समीहितानि विद्यां यथा प्राप्य विदः प्रभग्ना मार्ताण्डमाकाशमणिं तमीडे येन हि कामुस्मिककार्यजातं देवादिसन्तोषकरं विभाति योऽसौ विवस्वान् सकलार्थदाता मार्ताण्डमाकाशमणिं तमीडे ब्रह्मेश हरियादिसमस्तदावाः श्रुता हि नो चाक्षुषगोचरास्ते साक्षादसौ दृष्टिपुरागतो यो मार्ताण्डमाकाशमणिं तमीडे सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्याशुरथाङ्गवर्गः गावो मृगाः समुदिताश्चरन्ति मार्तण्डमाकाशमणिं तमीडे आशाः समस्ता मुदिता भवन्ति गाढं तमोद्योर्विजहाति विश्वक ग्राम्या जनः कर्मणि सम्प्रवृत्तः मार्तण्डमाकाशमणिं तमीडे स्वाहा स्वधाकाररवं द्विजेन्द्रः कुर्वन्ति कुत्रापि च वेदपाठं पान्था मुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति गायन्ति नृत्यन्ति नमन्ति भक्त्या मार्तण्डमाकाशमणिं तमीडे छात्रः सतीर्थे रथवा वयस्य सार्धं हसन्तो निकटं गुरूणां गच्छन्ति विद्या ध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे शीतार्तदेहा मनुजः प्रसन्नः कुर्वन्ति कार्याणि समीहितानि विद्यां यथा प्राप्य विदः प्रभग्ना मार्ताण्डमाकाशमणिं तमीडे येन हि कामुस्मिककार्यजातं देवादिसन्तोषकरं विभाति योऽसौ विवस्वान् सकलार्थदाता मार्ताण्डमाकाशमणिं तमीडे ब्रह्मेश हरियादिसमस्तदावाः श्रुता हि नो चाक्षुषगोचरास्ते साक्षादसौ दृष्टिपुरागतो यो मार्ताण्डमाकाशमणिं तमीडे सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति
नूनं सूर्यप्रसादतः